भास्कराचार्य विरचिता लीलावती द्वितीय खंडः क्षेत्र व्यवहारः त्रिसरक्षेत्रम् इष्टो बाहुर्यः स्यात् तत्स्पर्धिन्यान् दिशीतरो बाहुः त्रिसरे चतुरस्रे वा सा कोटिः कीर्तिता तज्ज्ञैः तत्कृत्योर्योगपदं कर्णो दुःकर्णवर्गयोर्विवरात् मूलं कोटिः कोटिश्रुतिकृत्योरन्तरात् पदं बाहुः राश्योरन्तरवर्गेण द्विघ्ने घाते युते तयोः वर्गयोगो भवेदेवन्तयोर्योगान्तराहतिः वर्गान्तरं भवेदेवं ज्ञेयं सर्वत्र धीमता कोटिश्चतुष्टयं यत्र दोस्त्रयं तत्र का श्रुतिः कोटिन्दोः कर्णतः कोटिश्रुतिभ्यां च भुजं वद साङ्घ्रित्रयमितो बाहु यत्र कोटिश्च तावति तत्र कर्णप्रमाणं किङ्गणकब्रूहि मे कृतम् वर्गेण महतेष्टेन हताच्छेदांशयोर्वधात् पदङ्गुणपदक्षिण्णच्छिद्भक्तं निकटं भवेत् इष्टो भुजोऽस्माद्विगुणेष्टनिघ्नादिष्टस्य कृत्यैकवियुक्तयाप्तं कोटिर्पृथक्श्रेष्ठगुणा भुजो न कर्णो भवेत् त्रयस्रमिदं तु जात्यम् इच्छाभुजस्तत्कृतिरिष्टभक्तादिस्थापितेष्टो न युतार्थिता वा तौ कोटिकर्णाविति कोटितो वा बाहुश्रुति चाकर्णी गदे सह भुजे द्वादशके यौ यौ कोटिकर्णवनेकधा प्रकाराभ्यां वदक्षिप्रन्तौ तावकर्णी गदौ इष्टेन निघ्नाद्विगुणाय च कर्णादिष्टस्य कृत्यैकयुजाय दाप्तं कोटिर्भवेत् सा पृथगिष्टनिघ्ने तत्कर्णयोरन्तरमत्र बाहुः पञ्चाशीतिमिते कर्णे यौ यावकर्णी गतौ स्यातां कोटिभुजौ तौ तौ वद कोविदसत्वरम् इष्टवर्गेण सैकेण द्विघ्नः कर्णोऽथवा ऋतः फलो न श्रवणः कोटिफलमिष्टगुणं भुजः इष्टयोराहतिर्द्विघ्ने कोटिर्वर्गान्तरं भुजः कृतियोगस्तयोरेव कर्णश्चाकर्णी गतः यैर्यैस्त्रस्रं भवेच्चात्यं कोटिदो श्रवणैः सहे त्रीनप्यविदितांस्तां क्षिप्रं ब्रूहि विचक्षण वंशाग्रमूलान्तरभूमिवर्गो वंशोद्धृतस्तेन पृथग्गितो नौ वंशौ तदर्धे भवतः क्रमेण वंशस्य खण्डे श्रुतिकोटिरूपे यदि सम्भुवेणुर्द्वित्रिपाणिप्रमाणः गणकपवनवेगादेकदेशे स भग्नः भुवि नृपमितहस्तेष्वङ्गलग्नं तदग्रं कतिषु मूलादेशु भग्नः करेषु स्तम्भस्य वर्गो हि बिलान्तरेण भक्तः फलं व्यालबिलान्तरालात् शोध्यन्तदर्धप्रमितैः करैः स्याद् विलाग्रतो व्यालकलापि योगः अस्ति स्तम्भतले बिलन्तदुपरि क्रीडाशिखण्डी स्थितः स्तम्भे हस्तनवोच्छ्रिते त्रिगुणिते स्तम्भप्रमाणान्तरे दृष्ट्वा हिम्बिलमपृजन्तमपतत्तीर्यक्षतस्योपरि क्षिप्रं ब्रूहितयोर्विलात् कदिमिते साम्येन गत्योरुतिः भुजाद्वर्गितात् कोटिकर्णान्तराप्तं द्विधा कोटिकर्णान्तरेणो न युक्तं तदर्धे क्रमात् कोटिकर्णो भवेतामिदं धीमता वेत्य सर्वत्र योज्यं सखे पदमतन्मज्जनस्थानमध्यं भुजः कोटिकर्णान्तरं पद्मदृश्यं नलः कोटिरेतन्मितं स्याद्यतोऽम्बः वदैवं समानीयपानीयमानं चक्रक्रं चाकुलितसलिले क्वापि दृष्टं तडागे तोयालुर्ध्वं कमलकलिकाग्रं वितस्ति प्रमाणं मन्दं मन्दं चलितपवनेनाहतं हस्तयुग्मे तस्मिन्मग्नं गणगणयक्षिप्रमम्भप्रमाणं द्विनिघ्नतालोच्छ्रितिसंयुतं यत् सरोन्दरन्तेन विभाजितायाः तालोच्छ्रितेस्तादसरोन्दरज्ञा उड्डीयमानं खलु लभ्यते तत् वृक्षाद्धस्तशतोच्छ्रयाच्छतयुगे वा बिङ्कपिः कोऽप्यगात् उड्डीयाधपरोत्तृतं श्रुतिपथेनोड्डीय किञ्चिद्रुमात् जातैवं समतातयोरिति गता उड्डीयमानं कियत् विद्वंश्चेत् सुपरिश्रमोऽस्ति गणिते क्षिप्रं तदा चक्षमेण कर्णस्य वर्गाद्विगुणाद्विशोध्य कोटियोगस्वगुणोऽस्य मूलं योगो द्विधा मूलविहीनयुक्तः स्यातान्तदर्धे भुजकोटिमाने दशसप्ताधिकाः कर्णत्रधिका विंशतिः सखे
भुजकोटियुतिर् यत्र तत्र ते मे पृथग्वद कोट्योरन्तरं शैलाः करणो यत्र त्रयोदश भुजकोटिः पृथक् तत्र वदाशु कणकोत्तम अन्योन्यमूलाग्रगसूत्रयोगाद् वेणोर्वधेयो गर्तेऽवलम्बः वंशौ स्वयोगेन हृतावभीष्ट भूत्नौ च लम्बो भयतः कुखण्डे पञ्चदश दशकरोच्छ्रयवेणोरज्ञातमध्यभूमिकयोः इतरेतरमूलाग्रगसूत्रयुतेर्लम्बमाचक्ष्व घृष्टोद्दिष्टं भुजक्षेत्रं यत्रैकबाहुतस्वल्पा तदितरभुजयुतिरथवा तुल्यान्येयन्तदक्षेत्रं चतुरस्रेति षट्यर्गा भुजास्त्रस्रेति षण्णवाः उद्दिष्टा यत्र घृष्टेन तदक्षेत्रं विनिर्दिशेत् त्रिभुजे भुजयोर्योगः तदन्तरगुणो भुवारुतो लब्ध्या द्विष्ठाभुरूनैता दलिता बाधेतयोः स्यातां स्वाबाधा भुजकृत्योः अन्तरमूलं प्रजायते लम्बः लम्बगुणं भूम्यर्धं स्पष्टं त्रिभुजे फलं भवति क्षेत्रे महीमनुमिता त्रिभुजे भुजौ तु यत्र त्रयोदशतिथिप्रमितौ वयस्य तत्रावलम्बकमथो कथयावबाधे क्षिप्रं तथा च समकोष्ठमितिं फलाख्याम् दशसप्तदशप्रमौ भुजौ त्रिभुजे यत्र नवप्रमामहि अबधे वदलम्बकं तथा गणितं गाणितिकाशु तत्र मे चतुरस्रक्षेत्रं सर्वदोरितिदलं चतुस्थितं बाहुभिर्विरहितं च तदहतेः मूलमस्फुटफलं चतुर्भुजे स्पष्टमेव मुदितं त्रिबाहुके भूमिश्चतुर्दशमितामुखमङ्कसङ्ख्यं बाहुत्रयोदश दिवाकरसंमितौ चेत् लम्बोऽपि यत्र रविसंख्यक एव तत्र क्षेत्रे फलं कथय यत्कथितं यदाद्यैः चतुर्भुजस्य निहतौ हि करणौ कथं ततोऽस्मिन् निहतं फलं स्यात् प्रसादितौ यच्छ्रवणौ यदाद्यैः सकल्पितत्वादितरत्र नस्तः तेष्वेव बाहुष्वपरौ च करणौ अनेकधा क्षेत्रफलं ततश्च लम्बयोः करणयोर्वैकम् अनिर्दिश्यात् परान् कथं पृच्छत्वनियतत्वेऽपि नियतं चापि तत्फलं सपृच्छकः पिशाचो वा वक्ता वा नितरान्ततः यो न वेत्ति चतुर्बाहुक्षेत्रस्य नियतां श्रुतिम् इष्टाश्रुतिस्तुल्यचतुर्भुजस्य कल्प्याथ तद्वर्गविवर्जिताय चतुर्गुणबाहुकृतिः सदीयं मूलं द्वितीयश्रवणप्रमाणम् अतुल्यकरणाभिहतिर्विभक्ता फलं स्फुटं तुल्यचतुर्भुजे स्यात् समश्रुतौ तुल्यचतुर्भुजे च तथा यतेतद्भुजकोटिघातः चतुर्भुजेऽन्यत्र समानलम्बे लम्बेन निघ्नं कुमुखैक्यखण्डम् क्षेत्रस्य पञ्चकृतितुल्यचतुर्भुजस्य करणौ ततश्च गणितं गणकप्रचक्षव तुल्यश्रुतेश्च खलु तस्य तथा यतस्य यद्विस्तृतसमिताश्रमितं च डेर्हिम् क्षेत्रस्य यस्य वदनं मदनारितुल्यं विश्वम्भरादिगुणितेन मुखेन तुल्या बाहुत्रयोदश नखप्रमितौ च लम्बः सूर्यैर्मितश्च गणितं वदतस्य किं स्यात् पञ्चाशदेकसहिता वदनं यदीयं पञ्चसप्ततिमिता प्रमितोश्च षष्ठ्या सव्यो भुजोऽधिगुणविंशतिसंमितोऽन्यः तस्मिन् फलं श्रवणलम्बमितिं प्रचक्ष्व ज्ञातेऽवलम्बे श्रवणश्रुतौ तु लम्बः फलं स्यान्यतन्तु तत्र चतुर्भुजान्तस्त्रिभुजेऽवलम्बः प्राग्वद्भुजौ करणभुजौ महीभूः यद्लम्बलम्बाश्रितबाहुवर्गविश्लेषमूलं कथिता बुधासा तदूनभूवर्गसमन्वितस्य यल्लम्बवर्गस्य पदंसकरणः इष्टोत्रकरणः प्रथमं प्रकल्प्य त्रिस्रेतुकरणो भयतस्थिते ये करणन्तयोक्ष्मावितरौ च बाहु प्रकल्प्यलम्बावबधाश्च साध्याः आबाधयोरेककुप्सयोर्यत्सादन्तरं तत्कृतिसंयुतस्य लम्बैक्यवर्गस्य पदं द्वितीयः करणो भवेत् सर्वचतुर्भुजेषु करणाश्रितस्वल्पभुजैक्यमुर्विं प्रकल्प्य तच्छेषभुजौ च बाहु साध्योऽवलम्बूत तथान्यकरणः सूर्या कथञ्चित् श्रवणो न दीर्घः तदन्यलम्बान्न लघुस्तथेदन्यात्वेष्टकरणसुधिया प्रकल्प्यः त्रिस्रेतुकरणो भयदस्थिते एतयोः फलैक्यं फलमत्र नूनं
समानलम्बस्य चतुर्भुजस्य मुखो न भूमिं परिकल्प्य भूमिं भुजौ भुजौ त्रस्रवदेव साध्ये तस्यामधे लम्बमिति स्ततश्च आबाधयो न चतुरस्रभूमिर्यल्लम्बवर्गैक्यपदं श्रुतिः स्यात् समानलम्बे लघुदोः कुयोगान्मुखान्यदोः संयुतिरल्पिका स्यात् द्विपञ्चाशन्मितवेग ततवारुंशन्मितौ भुजौ मुखं तु पञ्चविंशत्यातुल्यं किल अतुल्यलम्बकं क्षेत्रम् इदं पूर्वैरुदाहृतं षड्पञ्चाशत्षष्ठिश्च नियते कर्णयोर्मितिः कर्णौ तत्रापरो ब्रूहि समलम्बं च तच्छ्रुतिः कर्णाश्रितभुजघातैक्यम् उभयथान्योन्यबाधितं गुणयेत् योगेन भुजप्रतिभुजवधयो कर्णौ वदे विषमे अभीष्टजात्यद्वयबाहुकोटयः परस्परं कर्णहता भुजा इति चतुर्भुजं यद्विषमं प्रकल्पितं श्रुति तु तत्र त्रिभुजद्वयान्ततः बाह्वोर्वधः कोटिवधेन युक्स्यादेकाश्रुतिः कोटिभुजावधैक्यम् अन्या लघौ सत्यपि साधनेऽस्मिन् पूर्वैः कृतं यद्गुरुतन्न विद्मः सूचिक्षेत्रम् क्षेत्रे यत्र शतत्रयं क्षितिमिति स्तत्त्वेन्दुतुल्यं मुखं बाहुखोत्कृतिभिश्चरातिधृतिभिस्तुल्यौ च तत्र श्रुति एकाखाष्टयमैः समाधिथिगुणैरन्याथ तल्लम्बकौ तुल्यौ गोधृतिभिस्तथा जिनयमैर्योगाच्छ्रवो लम्बयोः तत्खण्डे कथया धरे श्रवणयोर्योगाच्च लम्बाबधाः तत्सूचीनिजमार्गवृद्धभुजयोर्योगाद्यथा स्यात् तथा साबाधं वदलम्बकं च भुजयोः सूच्याः प्रमाणे चके सर्वङ्गाणि दिक्प्रचक्ष्वनितरां क्षेत्रे त्रिदक्षोऽसि चेत् लम्ब तदाश्रितबाहोर्मध्यं सन्ध्याख्यमस्य लम्बस्य सन्ध्यूनाभुः पीठं साध्यं यस्याधरं खण्डं तत्सन्धिः परलम्बश्रवणाभिहतः परस्य पीठेन भक्तो लम्बश्रुत्सातामधः खण्डे लम्बौ भूम्नौ निज निज पीठविभक्तौ च वंशौ स्तः ताभ्यां प्राग्वत्श्रुत्योर्योगाल्लम्बः कुखण्डे च लम्बऋतो निजसन्धिः परलम्बगुणः समाभयो ज्ञेयः समपरसन्ध्योरैक्यं हारस्तेनो धृतौ तौ च समपरसन्धिभूद्नौ सूच्याबाधे पृथक् स्यातां हारऋतः परलम्बः सूचिलम्बो भवेद्भूर्णः सूचिलम्बघनभुजौ निज निजलम्बो धृतौ भुजौ सूच्याः एवं क्षेत्रक्षोधः प्राज्ञैस्त्रैराशिकात् क्रियते वृत्तक्षेत्रं व्यासे भनन्दाग्निहते विभक्ते खबाणसूरे परिधिश्च सूक्ष्मः द्वाविंशतिघ्ने विरुधे दशैले स्थूलोऽथवा स्याद्व्यवहारयोग्यः विष्कम्भमानं किल सप्त यत्र तत्र प्रमाणं परिधेः प्रचक्ष्व द्वाविंशतिर्यत्परिधिप्रमाणं तद्व्याससङ्ख्याञ्च सखे विचिन्त्य वृत्तक्षेत्रे परिधिगुणितव्यासपादः फलं तत् क्षुण्णं वेदैरुपरि परितः कन्दुकस्यैव जालं गोलस्यैवं तदपि च फलं पृष्ठजं व्यासनिघ्नं षड्भिर्भक्तं भवति नियतं गोलगर्भे जनाख्यं यद्व्यासस्तुरगैर्मितः किल फलं क्षेत्रे समे तत्र किं व्यासः सप्तमितिश्च यस्य सुमते गोलस्य तस्यापि किं पृष्ठे कन्दुकजालसन्निभफलं तस्यैव गोलस्य किं मध्ये ब्रूहि घनं फलं च विमलां चेद्वेत्सि लीलावतीम् व्यासस्य वर्गे भनवाग्निनिघ्ने सूक्ष्मं फलं पञ्चसहस्रभक्ते रुद्राहते शक्रहृतेऽथवा स्यात् स्थूलं फलं संव्यवहारयोग्यं घनीकृतं व्यासदलन्निजैकविंशांशयुग्गोलगनं फलं स्यात् व्यासयोगान्तरघातमूलं व्यासस्तदूनो दलितः शरः स्यात् व्यासाक्षरोनाक्षरसङ्गुणाच्च मूलं द्विनिघ्नं भवतीह जीवा जीवार्धवर्गे शरभक्तयुक्ते व्यासप्रमाणं प्रवदन्ति वृत्ते दशविस्तृतिवृत्तान्तः यत्र ज्याषणमिता सखे तत्रेषु वदबाणाज्जाबाणाभ्यां च विस्तृतिं त्रिद्व्यङ्काग्निनभैश्चन्द्रैः त्रिबाणाश्रयुगाष्टभिः वेदाग्निबाणखाश्वैश्च कखाभ्राभ्ररसैः क्रमात्
बाणेषु नखबाणैश्च दिद्विनन्देषु सागरैः कुरामदशवेदैश्च वृत्तव्यासे समाहते खगखाभ्रार्कसम्भक्ते लभ्यन्ते क्रमशो भुजाः वृत्तान्तस्त्रस्रपूर्वाणां नवास्रान्तं पृथक् पृथक् सहस्रद्वितयव्यासं यद्वृत्तं तस्य मध्यतः समत्रस्रादिकानां मे भुजानुद पृथक् पृथक् चापो न निघ्नपरिधिः प्रथमावयस्यात् पञ्चाहतः परिधिवर्गचतुर्थभागः आद्यो नितेन खलु तेन भजेत् चतुर्घ्न व्यासाहतं प्रथममाप्तमिह जकास्यात् अष्टादशांशेन वृते समानम् एकादिनिघ्नेन च यत्र चापं पृथक् पृथक् तत्र वदाशु जीवाङ्खार्कैर्मितं व्यासदलं च यत्र व्यासाब्धिघातयुतमौर्विकया विभक्तो जीवाङ्घ्रिपञ्चगुणितः परिधेः सुवर्गः लब्धो नितात् परिधिवर्गचतुर्थभागादाप्ते पदे वृत्तिदलात् पतिते धनुष्य विदिता इह ये गुणास्ततो वदतेषामधुना धनुर्मितिः यदि तेऽस्ति धनुर्गुणक्रिया गणिते गाणितिकाति नैपुणम् इति क्षेत्रव्यवहारः अथ घातव्यवहारः गणयित्वा विस्तारं बहुषु स्थानेषु तद्वितिर्भाज्या स्थानकमित्यासममितिरेवं दैर्घ्ये च वेधे च क्षेत्रफलं वेदगुणं घाते घनहस्तसंख्या स्यात् भुजवक्रतया दैर्घ्यं दशेशार्ककरैर्मितं त्रिषु स्थानेषु षट् पञ्च सप्तहस्तात्र विस्तृतिः यस्य घातस्य वेदोऽपि द्विचतुस्त्रिकरः सखे तत्र घाते कियन्तस्य घनहस्तात् प्रचक्षुवे मुखजतलजतद्दिति क्षेत्रफलैक्यमृतं षड्भिः क्षेत्रफलं सममेतद्वेदगुणं घनफलं स्पष्टं समखातफलत्रंशसूचिखाते फलं भवति मुखे 10-12 हस्ततुल्यं विस्तारदैर्घ्यं तु तले तदर्धं यस्यासखे सप्तकरश्च वेधः का खातसंख्या वद तत्र वाप्यां खाते थतिगुमकरतुल्यचतुर्भुजे च किंसात्फलं नवमितः किल यत्र वेदः वृत्ते तथैव दशविस्तृतिपञ्चवेधे सूचीफलं वदतयोश्च पृथक् पृथङ् अथ चितिव्यवहारः उत्स्रयेण गुणिते चिते किल क्षेत्रसम्भवफलं घनं भवेत् इष्टिका घनहृते घने चिते इष्टिका परिमितिश्च लभ्यते इष्टिकोच्छ्रहृतिश्चितेश्चितेस्तराश्च दृशदाञ्चितेरपि अष्टादशाङ्गुलं दैर्घ्यं विस्तारो 12 उच्छ्रीतिस्त्रङ्गुलायासामिष्टिकास्ताश्चितौ किलो यद्विस्तृतिर्पञ्चकराष्टहस्तं दैर्घ्यं च यस्याः त्रिकरोच्चतिस्य अस्याञ्चितौ किं फलमिष्टिकानां संख्या च का ब्रूहि कतिस्तराश्च क्राकचव्यवहारः पिण्डयोगदलमग्रमूलयो दैर्घ्यसङ्गुणितमङ्गुलात्मकं दारुदारणपथैः समाहतं षट्स्वरेषु विहृतं करात्मकं मूलेन खाङ्गुलमितोऽथ नृपाङ्गुलोऽग्रे पिण्डशताङ्गुलमितः किल यत्र दैर्घ्यं तद्दारुदारणपथेषु चतुर्षु किं स्याद्हस्तात्मकं वदसखे गणितं धृतं मे छिद्यते तु यदि तीरे गुप्तवत्पिण्डविस्तृतिहते फलं तदा इष्टिका त्रिदृशश्चितिश्चितिघातक्राक च व्यावहृतौ खलु मूल्यं कर्मकारजनसम्प्रतिपत्त्या तन्मृदुत्वकठिनत्ववशेन अथ राशिव्यवहारः यद्विस्तृतिर्पञ्चकराष्टहस्तं यद्विस्तृतिर्दन्तमिताङ्गुलानि पिण्डस्तथा षोडशेऽत्र काष्ठे छेदेषु तीर्यं नवसु प्रचक्ष्व किं स्यात् फलं तत्र करात्मकं मे अथ राशिव्यवहारः अणुषु दशमांशोऽणुष्वथैकादशांशः परिणमभागश्चूकिधान्येषु वेदः भवति परिधि षष्ठे वर्गिते वेदनिघ्ने धनगणितकरासु मागधास्ताश्रकारः समभूय किल राशि यस्य तत्स्थूलधान्यः परिधिपरिमितिः स्यात् हस्तषष्ठिर्यदीया प्रवदगणकखार्या किन्मिताः सन्ति तस्मिन् अथ पृथगणुधान्ये शूकिधान्ये च शीघ्रं द्विवेदसत्रिभागैकनिघ्नात्तु परिधेः फलं भित्त्यन्तर्बाह्यकोणस्य राशेः सगुणभाजितं परिधेर्भित्तिलग्नस्य राशेः 30 किलो अन्तःकोणस्य तस्यापि तिथितुल्यकराः सखे
बहिष्कोणस्य तस्यापि पञ्चघ्न नवसम्मितिः तेषामाचक्ष्वमे क्षिप्रं घनहस्तान् पृथक् पृथक्। अथ छायाव्यवहारः। छाययोः किरणयोरन्तरे हेतयो वर्गविश्लेषभक्तारसादृशव सैकलब्धेः पदघ्नं तु करणान्तरं भान्तरेणोनुयुक्तं दजेस्तप्रभे नन्दचन्द्रैर्मितं छाययोरन्तरं कर्णयोरन्तरं विश्वतुल्ययोः ते प्रभे वक्तयो युक्तिमान् वेत्त्यसौ व्यक्तमव्यक्तयुक्तं हि मन्येऽखिलम्। शङ्कुप्रदीपतलशङ्कुतलान्तरघ्नः छाया भवेद्विनरदीपशिखौ च भक्तः शङ्कुप्रदीपान्तरभूस्त्रिहस्सा दीपोत्सतिः सार्धकरत्रया चेत् शङ्को सदार्काङ्गुलसम्मितस्य तस्य प्रभा स्यात् कियतीर्वदाशु छायोधृते तु नरदीपतलान्तरग्ने शङ्कौ भवेन् नरयुते खलु दीपकौच्यम् प्रदीपशङ्क्वन्तरभूस्त्रिहस्ता छायाङ्गुले षोडशभिः समाचेत् दीपोषधिः स्यात् कियती तथाभ्यां प्रदीपशङ्क्वन्तरमुच्यतां मे विशङ्कुदीपोच्छ्रयसङ्गुणाभा शङ्कुधृता दीपनरान्तरं स्यात् छायाग्रयोरन्तरसङ्गुणाभा छाया प्रमाणान्तरहृद्भवेद्भुः भूशङ्कुघातः प्रभया विभक्तः प्रजायते दीपशिखौ च मेवम् त्रैराशिकेनैव यदेतदुक्तं व्याप्तं स्वभेदैर्हरिणेव विश्वम् शङ्कोर्भार्कमिताङ्गुलस्य सुमते दृष्टाखिलाष्टाङ्गुला छायाग्राभिमुखे करद्वयमितेऽन्यस्य देशे पुनः तस्यैवार्कमिताङ्गुला यदि तदा छाया प्रदीपान्तरं दीपौ चञ्चकीयद्वदव्यवहृतिं छायाभिधां वेत्सि चेत् यत्किञ्चिद्गुणभागहारविधिना बीजेऽत्र वा गण्यते तत्रैराशिकमेव निर्मलधियामेवावगम्यं विदाम् एतद्यद्बहुधा स्मदादिजडधीधिबुद्धिबुद्ध्या बुधैः तद्भेदान् सुगमान् विधाय रचितं प्राज्ञैः प्रकिरणादिकम्। अथ गुप्तकव्यवहारः। भाज्योहारः क्षेपकश्चापवर्तः केनाप्यादौ सम्भवे गुप्तकार्थं येन छिन्नो भाज्यहारौ न तेन क्षेपश्चेत्तद्दुष्टमुद्दिष्टमेव परस्परं भाजितयोरेवोर्यः शेषस्तयोः स्यादपवर्तनं सः तेनापवर्तेन विभाजितौ यौ तौ भाज्यहारौ दृढसंज्ञिकौ सह मिथौ भजेतौ दृढभाज्यहारौ यावद्विभाज्ये भवतीह रूपं फलान्यधोदस्वदधो निवेश्य क्षेपस्तथान्ते खमुपान्तिमेन सोर्ध्वे हतेन्तेन युते तदन्त्यन्त्यजेन्मुहुः स्यादिति राशियुग्मम् ऊर्ध्वो विभाज्येन दृढेन दष्टः फलं गुणः स्यादधरो हरेण एवं तदैवात्र यदा समास्ताः सुर्लब्धयश्चेद्विषमासदानीं यथा गतौ लब्धिगुणौ विशोध्यौ स्वतक्षणात् शेषमितौ ततौ सः एकविंशतियुतौ शतद्वयं यद्गुणं गणकपञ्चषष्ठियुक् पञ्चवर्जितशतद्वयो धृतं शुद्धिमेति गुणकं वदाशतम् भवति कुट्टविधेयुतिभाज्ययोः समपवर्तितयोरपि वा गुणः भवति यो युतिभाजकयोः पुनः स च भवेदपवर्तनसङ्गुणः शतं हतं येन युतन्नवत्या विवर्जितं वा वृगन्तषष्ठ्या निरग्रकं स्यान्मुदमे गुणन्तं स्पष्टं पटीयान् यदि कुट्टकेसि यद्गुणा योगजे तक्षणात् शुद्धे गुणाप्तिस्सो वियोगजे यद्गुणा गणकषष्ठिरन्विता वर्जिता च दशभिः षडुत्तरैः शास्त्रयोदशऋता निरग्रका तङ्गुणं गणक मे पृथग्वद गुणलब्ध्यो समङ्ग्राह्यं धीमता तक्षणे फलं हरदष्टेजनक्षेपे गुणलब्धि तु पूर्ववत् क्षेपतक्षणलाभाढ्या लब्धि शुद्धौ तु वर्जिता येन संगुणिता पञ्चत्रयोविंशतिसंयुता वर्जिता वा त्रिभिर्भक्ता निरग्रास्तुस्सको गुणः क्षेपाभावोऽथवा यत्र क्षेपशुद्धो हरो धृतः ज्ञेयः शून्यं गुणस्तत्र क्षेपो हारहृतः फलम् येन पञ्चगुणिताखसंयुता पञ्चषष्ठिसहिताश्रितेऽथवा सुस्त्रयोदशहृता निरग्रका तङ्गुणं गणकमे पृथग्वद क्षेपं विशुद्धं परिकल्प्यरूप
इष्टाः तत्स्वस्वहरेण युक्ते ते वा भवेतां बहुधा गुणाब्धि क्षेपं विशुद्धं परिकल्प्य रूपं पृथक्तयोरे गुणकारलब्धि अभीप्सितक्षेपविशुद्धिनिघ्ने सहारदष्टे भवतस्तयोस्ते कल्प्यात शुद्धिर्विकलावशेषं षष्ठिश्च भाज्यः कुलिनानिहारः तज्जं फलं सुर्विकलागुणस्तु लिप्ताग्रमस्माच्च कलालवाग्रम् एवं तदुर्ध्वे च तथाधिमासौ अग्रावकाभ्यां दिवसारविन्दोः एको हरश्चेद्गुणकौ विभिन्नौ तदा गुणैक्यं परिकल्प्य भाज्यम् अग्रैक्यमग्रं कृतौक्तवद्यः संश्लिष्टसंज्ञस्फुटपुट्टकोऽसौ कः पञ्चनिघ्नोऽभिरुतस्त्रिषष्ट्या सप्तावशेषु तस एव राशिः दशाः तस्याद्भिरुतस्त्रिषष्ट्या चतुर्दश अग्रोवदराशिमेनम् अङ्कपाशव्यवहारः स्थानान्तमेकादिचयाङ्कघातो सङ्ख्याविभेदानियतैः सुरङ्कैः भक्तोऽङ्कमित्याङ्कसमासनिघ्नो स्थानेषु युक्तोमिति संयुतिः स्यात् द्विकाष्टकाभ्यां त्रिनवाष्टकैर्वा निरन्तरं द्वादिनवावसानैः सङ्ख्याविभेदाः कति सम्भवन्ति तत्सङ्ख्यैक्यानि च पृथग्वदाशु पाशाङ्कुशाहिडमरूककपालशूलैः खड्वाङ्गशक्तिशरचापयुतैर्भवन्ति अन्योन्यहस्तकलितैः कतिमूर्तिभेदाश्शम्भोर्हरेरिव गदारिसरोजशङ्खैः यावत् स्थानेषु तुल्याङ्कास्तद्भेदैः सुपृथक्कृतैः प्राग्भेदाभिरुताभेदास्तत्सङ्ख्यैक्यञ्च पूर्ववत् द्विद्वेकभूपरिमितैः कतिसङ्ख्यकास्तु स्थाशाञ्युतिश्च गणकाशमप्रचक्ष्व अम्बोधिकुम्भशरभूतशरैस्सथाङ्कैश्चेद्यङ्कपाशविधियुक्तिविशारदोऽसि स्थानान्तमेकापचितान्तमाङ्क घातो समाङ्कैश्चमिति प्रभेदाः स्थानषट्कसितैरङ्कैरन्योन्यङ्केन वर्जितं कतिसङ्ख्याविभेदाः स्युः यदि वेत्सि निगद्यताम् निरेकमङ्कैक्यमिदं निरेकस्थानान्तमेकापचितं विभक्तं रूपादिभिस्सन्निहते समास्युस्थानान्तमेकानियतेऽङ्कयोगे नवान्वितस्थानकसङ्ख्यकाया गुणेऽङ्कयोगे गणितं तु वेद्यं संक्षिप्तमुक्तं प्रसृताभयेन नान्तोऽस्ति यस्मात् गणितार्णवस्य पञ्चस्थानस्थितैरङ्कैर्यत्र योगस्त्रयोदश कतिसङ्ख्याविभेदाः स्युः यदि वेत्सि निगद्यताम् न गुणो न हरो न कृतिर्न घनः पृष्ठस्तथापि दुष्टानां गर्वितगणकपटूनां भवति निपातोऽङ्कपाशेऽस्मिन् येषां सुजातिगुणवर्गविभूषिताङ्गी शुद्धाखिलव्यवहृति खलु कण्ठसक्ता लीलावतीह सरसोक्तमुदाहरन्ति तेषां सदैव सुखसम्पदुपैति वृद्धिम् इति भास्कराचार्यविरचिता लीलावतिः।